नमस्सर्वेभ्यः। अद्य प्रौढमनोरमायाः अत्सन्धिप्रकरणे सप्तमः पाठः। मार्च मासस्य 29 दिनाङ्कः। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। ध्यायन् ध्यायं परं ब्रह्म स्मारं स्मारं गुरोर्गिरः सिद्धान्तकौमुदी व्याख्यां कुर्मः प्रौढमनोरमाम्। So Atsandhi Prakarana. We were in the middle of the Atsandhi Prakarana, but it's been a break of 2 weeks of classes. So it's actually a break of 3 weeks since we had the last class. So just to get us all back, including me, into the the actual text, which we have lost touch of. Let's do a recap starting with the beginning of Atsandhi Prakarana. Okay, but it's better to spend some time so that we get back into the flow of thought as given in the text. So what have we been studying in the Atsandhi Prakarana? It has not been many sutras, just 6 or 7. First sutra of the Prakarana was Iko Enachi. Iko Enachi ityatra praudhamanoromakarena किं प्रतिपादितम् इति चेत् प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा। यत्र यत्र प्रत्याहाराः प्रयुज्यन्ते तत्र सर्वत्र न केवलं तद्वाच्याः किन्तु तद्वाच्यवाच्याः गृह्यन्ते। प्रत्याहारवाच्याः माक्षेश्वरसूत्रपठिताः वर्णाः। आदिरन्त्येन सहेता इति प्रत्याहारविधायकं सूत्रम्, अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इत्युच्यते। माहेश्वरसूत्रे ये वर्णाः पठिताः तेषां ग्रहणं भवति प्रत्याहारेण। तत्र प्रत्येकं वर्णेन अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रानुगुणं तत्सवर्णानां सर्वेषामपि ग्रहणं भवति। अतः तद्वाच्यत्वं माहेश्वरसूत्रस्थवर्णानां यत्र केवलं ह्रस्वाः पठ्यन्ते तद्वाच्यवाच्यत्वं तु दीर्घाणां प्लुतानामपि भवति इति स्थितिः। तत्र प्रत्याहारेषु तद्वाच्यवाच्याः एव ग्राह्याः। सर्वत्र अच् इत्युक्ते सर्वे अकाराः अर्थात् ह्रस्वदीर्घप्लुतादयः सर्वेपि गृह्यन्ते इत्येव वक्तव्यम्। निरूढा लक्षणा, लक्षणया गृह्यन्ते। साक्षाद्वाच्यत्वं तु माहेश्वरसूत्रस्थानामेव, सावर्ण्यात् लक्षणया अर्थात् तत् समीपस्थत्वात् तत् सम्बद्धत्वात् लक्षणया तद्वाच्यवाच्याः अपि गृह्यन्ते। सा च लक्षणा निरूढा अर्थात् सर्वत्र रूढ्या स्वीक्रियते एव। केवलानां तद्वाच्यानां ग्रहणं कुत्रापि न भवति। अणुदित्सवर्णस्य इत्यत्र अथवा नाज्झलौ इति सवर्णग्रहणात् पूर्वं यत् सूत्रं तत्रैव भवति। अन्यत्र सर्वत्र प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा। तेन किं भवति? इको एणचि इत्युक्ते इक् पदेन षट्षष्टिः गृह्यन्ते। इ उ ऋ इति सन्ति। इकारेण 18, उकारेण 18, ऋ वर्णयोः 30, आहत्य षट्षष्टिः वर्णाः। यण् पदेन तु 7 अर्थात् यो व ऋ तत्र यवलानां अनुनासिकानाम् अपि ग्रहणात् 7। अतः यथासङ्ख्यमनुदेशसमानाम् इत्यनेन निर्वाहः कर्तुम् अशक्यः। We cannot apply यथासङ्ख्यमनुदेशसमानाम् because there is no यथासङ्ख्य, I mean samasankhya. Only when there is equal numbers of sthani and adesha we can apply that. So here there is 66 on one hand and 7 on the other hand. So it is impossible to manage through यथासङ्ख्या. लक्षणायाः पूर्वं अर्थात् शक्तिः यत्र वर्तते अर्थात् साक्षात् तद्वाच्यानां ग्रहणं तत्रैव यथासङ्ख्यं कुर्मः इति चेत् अर्थात् साक्षात् यदा प्रत्याहारेण माहेश्वरसूत्रस्थवर्णाः उच्यन्ते तत्रैव यथासङ्ख्यम् अनुदेशः इति कर्तुं शक्यते वा इति पृष्टे तत्रापि न शक्यते। कुतः? इ उ ऋ ल इत्यस्ति, एवं य व ऋ ल तत्र यथासङ्ख्ये कृते ऋकारस्य रेफः लकारस्य लकारः इति
निर्णयः क्रियते ततः परं यदा सवर्णानां ग्रहणं भवति तदा ऋकारेण लकारस्यापि ग्रहणं भवति इति कारणेन रेफादेशः ऋकारस्यापि रेफादेशः लकारस्यापि रेफादेशः एवं ऋकारस्यापि लकारादेशः लकारस्यापि लकारादेशः इति संकरो भवति अतः स्थानतः स्थाने अन्तरतमः इति स्थानसाम्यादेव अत्र स्थान्यादेशनिर्णयः कर्तव्यः इति प्रौढमनोरमाकारस्य सिद्धान्तः प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा दीर्घाज्यसि च इति ज्ञापकात् ल्वादिभ्यः इति निर्देशाच्च तेन इक्शब्देन षट्षष्टिः गृह्यन्ते यण्शब्देन सप्त भाव्यमानत्वेन सवर्ण अग्राहकत्वेऽपि गुणानाम् अभेदकत्वेन अनुनासिकानामपि यवलानां ग्रहणात् अतो नास्ति यथासङ्ख्यम् न च लक्ष्यार्थबोधात् पूर्वभाविनं शक्यार्थबोधमादाय यथासङ्ख्यमस्तु इति वाच्यम् एवमपि तृतीयचतुर्थाभ्यां ऋकारलकाराभ्यां प्रत्येकं 30 उपस्थितौ लवर्णानां रेफादेशस्य ऋवर्णानां लादेशस्य च प्रसङ्गात् तस्मादिह स्थानेन्तरतमः सूत्रेणैव इष्टसिद्धिः इत्यभिप्रेत्याह स्थानतान्तर्यादिति अग्रिमं सूत्रमस्ति अनचि च अतः परस्यैरः द्वेवास्तः न त्वचि इति सूत्रार्थः अत्र सूत्रस्य वैकल्पिकत्वं प्रतिपादयन्ति दीक्षिताः अर्थात् द्वेवास्तः इदं द्वित्वं विकल्पेनैव भवति इति सिद्धान्तः अस्य द्वित्वस्य वैकल्पिकत्वे सति सूत्रत्रयस्य वैयर्थ्यम् अपि प्रतिपादितम् त्रिप्रभृतिषु शाकटायनस्य द्वित्वं न इति निषेधः सर्वत्र शाकल्यस्य शाकल्याचार्यस्य मते सर्वत्र द्वित्वं न भवति इति निषेधः दीर्घाद् आचार्याणां यत्र दीर्घात् परस्य द्वित्वं न भवति आचार्याणां मते इति सूत्रत्रयम् एतत् सूत्रत्रयमपि वैकल्पिकम् इति प्रतिपाद्यते एतेषां वैयर्थ्यं यदा द्वित्वमेव विकल्प्यते तर्हि द्वित्वरहितम् एकं रूपं सिद्ध्यत्येव तथा सति पुनः द्वित्वनिषेधस्य किं प्रयोजनम् यदि द्वित्वनिषेधः नित्यः तदा किञ्चित् प्रयोजनं स्यात् किन्तु एतत् अत्र सर्वत्र शाकटायनस्य शाकल्यस्य दीर्घादाचार्याणाम् इत्यत्र आचार्याणां नामग्रहणं विकल्पसिद्ध्यर्थम् इति प्रतिपादितम् अर्थात् विकल्पेन निषेधः द्वित्वसहितमेकं रूपं द्वित्वरहितमेकं रूपं साक्षात् द्वित्वमेव यदा विकल्पेन विधीयते तदा वैकल्पिकनिषेधेन न किमपि प्रयोजनम् अतः एतानि त्रीणि सूत्राणि न कर्तव्यानि इति दीक्षितानां मतम् अनसि च द्वे वा इति यरोनुनासिक इति सूत्रात् वाग्ग्रहणम् अनुवर्तते इति नाज्झलौ इति सूत्रे कैयटः एवञ्च सर्वत्र शाकल्यस्य इति सूत्रं तत् प्रपञ्चभूतं पूर्वोत्तरसूत्रद्वयञ्च नारम्भणीयम् इति भावः यत्तु दीर्घादाचार्याणाम् इति सूत्रे आचार्यग्रहणं पूजार्थम् इत्यभिप्रेत्य वाक् इति भाष्योदाहृते विकल्पे उपपत्तिचिन्तार्थं क्लिश्यन्ते तन्मुधैव पूजार्थितायाः प्रामाणिकैः अनुक्तेः त्रिप्रभृतिषु इति सूत्रे शाकटायनग्रहणस्यापि तथापत्तेः न च इष्टापत्तिः संस्कर्ता इति त्रिसकारपर कैयटहरदत्तादिग्रन्थविरोधात् स्वग्रन्थविरोधाच्च अत एव प्रातिशाख्यभाष्येऽपि आत्वारथम् इति मन्त्रे तकारस्य द्वित्वविकल्पः उदाहृतः माधवेन च आस्ते इत्यत्र सकारस्य द्वित्वविकल्पः उक्तः एवञ्च धात्रंशः इत्यत्र तकारस्य द्वित्वम् असत् इत्युक्तिरेव असति इति दिक् अग्रिमं सूत्रमस्ति स्थानिवदादेशो अनल्विधौ One note, while we are reading this, please try to understand each and every pankti of the text as we read it. If you do not understand anywhere, if you have a question, please feel free to raise it so that we can discuss it again. There is nothing wrong in not understanding a Shastra pankti the first time. Okay, Shastra is always like that. You will start to understand well only when we do it twice or thrice. That is the purpose of all these revision also. So when we keep going back to it again, we understand. So if there is any case where
you feel more explanation is required or you would like to hear it again, please feel free to ask. So the third sutra of the prakarana is Sthanivaladesho nalvidhau. Adeshah sthanivat syat natu sthanyalaashe vidhau. Iti sutrarthah dikshitanaam. Tatra के आदेशाः स्थानिवत् भवन्ति इत्यत्र धात्वङ्गकृत् तद्धिताव्ययसुप्तिङ् पदादेशाः इति प्रक्रियाकौमुद्याम् उच्यते. एते एव आदेशाः स्थानिवत् भवन्ति इति तच्च निराक्रियते दीक्षितैः. किमर्थम् एतत् सर्वं वक्तव्यम्? धातु अङ्ग कृत् तद्धित अव्यय सुप्तिङ् पद इति अष्टौ पदार्थाः गृह्यन्ते. किं तत् परिगणनम् उदाहरणमात्रम्. यदि परिगणनम् इत्युच्यते अर्थात् एतेषामेव आदेशाः स्थानिवत् भवन्ति अन्ये न भवन्ति इति तत् असाधु. यतः लुङ्लकारे चिलि लुङि इत्युक्त्वा चिलेः सिच् क्स अङ् इत्यादयः आदेशाः विधीयन्ते. तेषां सर्वेषामपि प्रत्ययत्वम् अपेक्ष्यते. प्रत्ययत्वे सत्येव इत्वादिकार्यं भवति इति. अत्र न अन्तर्भवति चिल्यादेशः. धातु अङ्ग कृत् तद्धित अव्यय सुप्तिङ् पद इत्यत्र नान्तर्भवति. अतः तेषां ग्रहणं न स्यात्. तर्हि तत्र स्थानिवद्भावः न स्यात्. पुनः श्नश्शानचः हलश्नश्शानझौ इत्यनेन श्ना इत्यस्य स्थाने शानजिदा इति आदेशो विधीयते. तत्र स्थानिवद्भावेन प्रत्ययत्वे सत्येव शकारस्य शानच् इत्यत्र लशक्वतद्धिते इति इत्संज्ञा भवति. स्थानिवद्भावः नास्ति. यतोहि पुनः धातवादिषु नान्तर्भवति इत्यतः स्थानिवद्भावस्य अभावे तत् न स्यात्. अतः परिगणनम् इति वक्तुं न शक्यते. अस्तु, केवलम् उदाहरणम्. एतादृशाः आदेशाः भवन्ति, एतादृशाः अन्येपि आदेशाः स्थानिवद् भवितुमर्हन्ति इति यदि उच्यते, तथापि अत्र अव्ययस्य अङ्गपदाभ्यां पृथक् ग्रहणवैयर्थ्यात्. अव्ययं भवति, अव्ययात् सुप्रत्ययः क्रियते, तच्च लुप्यते. लुप्ते प्रत्यये प्रत्ययलक्षणेन तत् पदं भवति. अतः पदस्य आदेशः इत्युक्ते एव अव्ययस्यापि ग्रहणं सिद्ध्यति. अथवा अङ्गम् इत्युक्ते सुप्रत्ययः क्रियते इत्यतः तदङ्गम्. अङ्गम् इत्यतः एव तत्र स्थानिवद्भावः सिद्ध्यति. पृथक् अव्ययग्रहणं किमर्थम् इति प्रश्नः. तस्य उदाहरणमपि किम्? क्त्वा इत्यस्य ल्यवादेशः उदाहरणत्वेन दीयते ग्रन्थे, तदपि न साधु. यतोहि तत्र अव्ययस्य आदेशः न, कृत् प्रत्ययस्य क्त्वा इति प्रत्ययस्यैव ल्यप् इति आदेशः. स च कृदादेशेन तत्र स्थानिवद्भावः सिद्ध्यति. अतः अव्ययग्रहणं मन्दप्रयोजनम्. एवञ्च एतद्यदुक्तं धात्वङ्गकृत् इति तत् परिगणनमपि भवितुं नार्हति, उदाहरणमपि भवितुं नार्हति. अतः न वक्तव्यम्. तर्हि किं वक्तव्यम्? आदेशस्थानिवद् भवति. सर्वोऽपि आदेशः शास्त्रे यो यो विहितः स सर्वोऽपि स्थानिवद् भवति इत्येव वक्तव्यम् इति दीक्षितानां मतम्. ततः अनल्विधौ इति किम् इति प्रश्नः. तेन तस्मात् तस्य तस्मिंश्च विधौ मा भूत्. अलाविधिः, अलः परस्य विधिः, अलोविधिः, अलिविधिः इति चतुर्विधः विग्रहः क्रियते. यत्र किमपि कार्यम् अलाव्यवधानम् आश्रित्य प्रवर्तते तत्र स्थानिवद्भावो न भवति. अलः परस्य यत्किञ्चित् कार्यं विधीयते तत्रापि स्थानिवद्भावो न भवति. अलस्थाने यो विधिः तत्र स्थानिवद्भावः नास्ति. अलिपरे यो विधिः तत्रापि स्थानिवद्भावः नास्ति इति चतुर्विधाः विग्रहाः अत्र प्रदर्शयितुं शक्याः. सर्वत्र स्थानिवद्भावनिषेधः सिद्ध्यति इति प्रत्येकम् उदाहरणान्यपि दर्शितानि. ततः तृतीयः अंशः स्थान्यवयव अलाश्रयणे एव स्थानिवद्भावनिषेधः. यत्र कार्यं यत् प्रवर्तयितुमिष्यते तत् स्थानिभूतम् अलम् आश्रित्य प्रवर्तते, तत्रैव स्थानिवद्भावनिषेधः. यदि आदेशे स्वतः सिद्धम् अलम् आश्रित्य प्रवर्तते विधिः, तत्र स्थानिवद्भावनिषेधः नास्ति. यथा रामाय, राम इति प्रातिपदिकात् चतुर्थ्येकवचने ङे प्रत्यये
ङेर्यः इत्यनेन ङेः आदेशः क्रियते राम य अस्ति सुपि च इत्यनेन दीर्घः कर्तव्यः यण्यादौ सुपि परे दीर्घः भवति इत्यर्थः तत्र यण्यादित्वं यञ् इति वर्णमाश्रित्य अलाश्रयः विधिः तत्र यण्यादित्वं य इति स्वतः आदेशे एव अस्ति स्थान्यलाश्रयः न it does not depend on an al in the sthani it depends on an al in the adesha अपरञ्च अस्ति सुप् इति सुप्त्वं तु स्वयं य इत्यत्र नास्ति स्थानिवद्भावेन सुप्त्वम् अपेक्ष्यते अल् तु स्वयम् अस्ति अतः तत्र स्थानिवद्भावनिषेधो नास्ति यत्र स्थानिभूतम् अलमाश्रयते विधिः तत्रैव स्थानिवद्भावनिषेधः इत्युक्तत्वात् रामाय इत्यत्र स्थानिवद्भावः भवति किञ्च यथा कथञ्चिदाश्रयणे अपि निषेधः यः विधिः अलाश्रयः तत्र अल् अलः प्राधान्येन आश्रयणे अपि स्थानिवद्भावनिषेधो भवति अप्राधान्येन गौणत्वेन आश्रयणे अपि स्थानिवद्भावनिषेधः भवति यथा आर्धधातुकस्य ड्वलादेः इत्युच्यते वलादेः आर्धधातुकस्य इडागमः आर्धधातुकस्य इडागमः विधीयते आर्धधातुकमेव तत्र प्रधानं वलादित्वं तु तस्य विशेषणत्वात् अप्रधानं तथापि तद्विधौ कर्तव्ये स्थानिवद्भावो न भवति इति प्रदर्श्यते एते चत्वारः अंशाः मनोरमायां द्रष्टव्याः स्थानिवदादेशः धात्वङ्गकृत्तद्धिताव्ययसुक्तिं पदादेशाः इति प्राचोक्तम् किं तत् परिगणनम् उदाहरणमात्रं वा नाद्यः सिच् क्स चङ् अङादीनां श्नादेशस्य शानचश्च असङ्ग्रहापत्तेः नान्त्यः अव्ययस्य अङ्गपदाभ्यां पृथग्ग्रहणवैयर्थ्यात् प्रस्तुत्य इति वृत्तिकारोक्तं तदुदाहरणमपि मन्दम् क्त्वामात्रस्य अनव्ययत्वात् कृत्वेन सिद्धत्वाच्च इत्याशयेनाः आदेश इति अनल्विधाविति किं तेन तस्मात् तस्य तस्मिंश्च विधौ माभूत् तत्र अलाविधौ यथा व्यूढोरस्केन अत्र सकारस्य स्थानिवत्वेन विसर्गवदर्थत्वमाश्रित्य अड्व्यवाये इति नत्वं प्राप्तम् अलः परस्य द्यौः पन्थाः हल्न्यादिलोपो न अलोविधौ द्युकामः वलिलोपो न अलिविधौ यजेः क्तः क इष्टः हसि च इत्युक्तं न अल् च इह स्थान्यवयव एव गृह्यते तेन रामाय इत्यादौ सुपि च इति दीर्घः सिद्धः तद्विधौ हि यज्ञादित्वम् आश्रितम् यञ्च आदेशावयवः न तु स्थान्यवयव इति तदेतत् सकलमभिप्रेत्याह न तु स्थान्यलाश्रय इति आश्रयणं चेह यथा कथञ्चित् न तु प्राधान्येनैव इत्याग्रहः तेन प्रपठ्य इत्यत्र अलादिलक्षणः इति न तन्निषेधादिति स्थानिवत्वनिषेधादित्यर्थः प्रकरणे चतुर्थं सूत्रम् अचः परस्मिन् पूर्वविधौ अल्विध्यर्थमिदम् इदं किमर्थम् अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः स्थानिवत् स्यात् स्थानिभूतादचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये अचः आदेशः केवलस्य अकारस्य अचः स्वरस्य स्थाने यः आदेशः सः स्थानिवद्भवति अल्विधावपि अल्विध्यर्थमिदम् इत्येव यतोहि अनल्विधौ तु पूर्वेणैव स्थानिवदादेशो अनल्विधौ इत्यनेन स्थानिवद्भावः सिद्ध्यति अल्विधावपि ईदृशस्य आदेशस्य स्थानिवद्भावो भवति इत्येतदर्थमिदम् किं प्रयोजनं वव्रश्च दर्श्यते तत्र वृश्च इति धातोः लिट्लकारे उरत् इत्यनेन वर्श्च इति भवति तत्र व्रश्च इति स्थिते आदौ सम्प्रसारणं भवति सम्प्रसारणेन ऋकारः ऋकारस्य उरदत्वं वर्श्च वव्रश्च इति स्थिते पुनः वकारस्य सम्प्रसारणं प्राप्नोति आदिमवकारस्य अभ्यासस्य लिट्यभ्यासस्य उभयेषाम् इत्यनेन तत्र यः अकारः ऋकारस्य आदेशः कृतः तस्य स्थानिवद्भावेन अचः परस्मिन् पूर्वविधौ इति स्थानिवद्भावेन पुनः ऋकारत्वम् अङ्गीकृत्य न सम्प्रसारणे सम्प्रसारणम् इति निषेधः प्रवर्त्यते तदेव अस्य सूत्रस्य एकं प्रयोजनम् अल्विधौ अपि स्थानिवद्भावः भवति
किञ्च अपरः विशेषः अत्र भावातिदेशस्य अभावातिदेशस्य उभयोः अङ्गीकारः अस्ति अचः परस्मिन् पूर्वविधौ इत्यत्र स्थानिवदादेशो अनल्विधौ इति सूत्रे तु भावातिदेशः एव अङ्गीक्रियते अत्र तु अभावातिदेशो अपि अङ्गीक्रियते कोऽयम् अभावातिदेशः स्थानिनि सति यद् भवति आदेशे सत्यपि तद् भवति इति भावातिदेशः स्थानिनि सति यन्न भवति आदेशेऽपि तन्न भवति इति अभावातिदेशः अत्र उभयोः ग्रहणमस्ति भावातिदेशः यथा नायकः इत्यस्ति नुल् प्रत्ययः तत्र वो इत्यस्य युवोरनाको इत्यनेन अकादेशः तत्र स्थानिनि अर्थात् नुलि सति यद्भवति अर्थात् वृद्धिः भवति नूलः णित्वात् नुल् नित् इत्यतः अचोर्णिति इत्यनेन वृद्धौ नाय् इति नै इति भवति नि इत्यस्य आदेशे सत्यपि तद् भवति सो इवन आफ्टर वी डू द आदेश वी स्टिल अप्लाई इट अतः नै अकः नायकः इति भवति इति भावातिदेशः स्थानिनि यन्न भवति तदादेशे सत्यपि न भवति इति अभावातिदेशः Sorry, that was the nayakah was an example for sthanivadadesho analvidhau. Tatra vu ityasya sthane akadeshah sthanivadadesho analvidhau ityatra bhavatideshasya udaharanam. It is bhavatidesha, but not by achah parasmin purvavidhau, but by sthanivadadesho analvidhau. Tatra bhavatideshah eva angikhriyate, abhavatideshah नाङ्गीक्रियते. अत्र तु उभयोः अंगीकारः अस्ति यथा वव्रश्च इत्यत्रैव ऋकारे सति यन्न भवति अर्थात् वकारस्य सम्प्रसारणं न भवति तत् आदेशे सत्यपि न भवति इत्यतः अभावातिदेशस्यापि अंगीकारः अचः परस्मिन् पूर्वविधौ इत्यत्र अस्ति इति द्वितीयः विशेषः उभयोः सूत्रयोः किञ्च पूर्वविधौ इत्युच्यते पूर्वस्य विधिः कस्मात् पूर्वस्य इति प्रश्नः So, kasmat purvasya purvatvam sapeksham. It required something earlier to what or before what. Iti avadhihi apekshate. Kaha avadhihi? Adeshat purvasya vidhau iti va. Sthaninah purvasya vidhihi iti va. Nimittat purvasya vidhihi iti va. Iti prashnaha. Tatra sthanibhutad achaha purvatvena drishtasya. So, यः स्थानी पूर्वमासीत् इदानीं न दृश्यते इति सत्यं किन्तु पूर्वं यः स्थानित्वेन दृष्टः तस्मात् पूर्वः यः आसीत् तस्य विधौ स्थानिवद्भावः प्रवर्तते अचः परस्मिन् पूर्वविधौ इति निर्णयः एते अंशाः मनोरमायाम् अचः परस्मिन् पूर्वविधौ अल्विध्यर्थमिति तेन वव्रश्च इत्यत्र वस्य सम्प्रसारणं न उरदत्वस्य स्थानिवत्वेन सम्प्रसारणतया न सम्प्रसारणे सम्प्रसारणम् इति निषेधात् न च उरदत्वं परनिमत्तन्नेति वाच्यम् अङ्गाक्षिप्ते प्रत्यये परे तद्विधानात् प्रागभ्यासविकारेभ्यो अङ्गाधिकारः इति पक्षं दूषयित्वा आसप्तमसमाप्तेः इति पक्षस्यैव आकरे सिद्धान्तितत्वात् किञ्च पूर्वसूत्रेण स्थानिप्रयुक्तम् अतिदिश्यते न तु आदेशप्रयुक्तं वार्यते नायकः पावकः इत्यादौ एचोयवायावः इत्यादीनाम् अप्रवृत्तिप्रसङ्गात् अनेन तु वार्यते शब्दाधिकारमाश्रित्य भावाभावयोः उभयोरपि अतिदेशोऽयम् इति स्वीकारात् न पदान्त इति सूत्रे यलोपदीर्घादिग्रहणं चेह लिङ्गम् अत एव गणयति इत्यादौ न वृद्धिः स्थानिनि सति अभवन्त्याः तस्याः आदेशे अपि अभावातिदेशात् उक्तञ्च काममतिदिश्यतां वा सच्च असच्चापि नेहभारोऽस्ति इति स्यादेतत् पूर्वत्वस्य सावधित्वेन सन्निहितस्यैव अवधित्वम् उचितम् सन्निहितञ्च इह त्रयम् स्थानी आदेशः निमित्तञ्च तत्र न तावत् स्थानी अवधिः तस्य आदेशेन अपहारात् नापि आदेशनिमित्ते वैयाकरणः इत्यत्र ऐकारस्य आयादेशापत्तेः इत्याशङ्क्य आह अचः पूर्वत्वेन दृष्टस्य इति पूर्वत्वम् उपलक्षणं न तु विशेषणम् इति भावः एतेन अचः पूर्वत्वविज्ञानाद् ऐचोसिद्धम् इति वार्तिकं व्याख्यातम्
अग्रिमं सूत्रमस्ति न पदान्तद्विर्वचन वरेयलोपस्वरसवर्णानुस्वार दीर्घजश्चर्विधिषु। सूत्रे मनोरमायां मुख्यतः उदाहरणान्येव प्रदर्श्यन्ते। प्रत्येकं पदार्थस्य कथं स्थानिवद्भावनिषेधः, किं रूपम् इत्यादि उदाहरणानि प्रदर्श्यन्ते। तत्र एकः अंशः विशेषेण चर्चितः। पदान्त इत्यस्य कोऽर्थः? पदस्य अन्ते यः विधिः तस्य तत्र स्थानिवद्भावः नास्ति इत्यर्थो वा, पदस्य यः यत् कार्यं क्रियते तत् यदि पदान्तः भवति तर्हि स्थानिवद्भावनिषेधः इति वा इति प्रश्नः। दीक्षितानां मते द्वितीयमेव साधु। अतएव पदस्य चरमावयवे कर्तव्ये इति सूत्रार्थः लिखितः। तस्य समर्थनं क्रियते। किमर्थं तथा वक्तव्यं? यत्र क्रियमाणेन कार्येण पदस्य चरमावयवः उत्पद्यते तत्रैव स्थानिवद्भावनिषेधः। अतः यत्र लोपः क्रियते, पदान्ते लोपः भवति, तत्र स्थानिवद्भावनिषेधः नास्ति। यतः लोपः, लुप्तः वर्णः पदस्य चरमावयवः भवितुं नार्हति। अतः लोपे कर्तव्ये स्थानिवद्भावनिषेधः न भवति इति उच्यते। न पदान्तद्विर्वचन वरेयलोपस्वरसवर्णानुस्वार दीर्घजश्चर्विधिषु पदस्य चरमावयवे इति। वृक्षं वेतीति वृक्षवीः, वातीति वृक्षवाः, तमाचष्टे वृक्षव विच इह लोपोव्योः इति वलोपो न स्थानिवत्वात्। न च न पदान्त इति निषेधः इह विधेयस्य लोपस्य पद अनवयवत्वात्। पदान्तस्य स्थाने विधौ न इति व्याख्याने तु नेदं सिद्ध्येत्। सुबन्ताण्णिच इति हरदत्तादिमते अन्तर्वर्तिसुपा पदत्वात्। न च इष्टवत् इत्यादिष्टेन निचिभत्वेन पदत्वबाधः नेर्लुप्तत्वात्। न च प्रत्ययलक्षणं वर्णाश्रयत्वात् इति भावः। द्विर्वचनादौ चेति यलोपादयः आदिशब्दग्राह्याः। वरे इति तु वरेयोजादेशः सः न स्थानिवदिति व्याख्येयम्। सह विवक्षाभावेऽपि निपातनाद्वन्द्वः सप्तं यलुक् च। अथोदाहरणानि। पदान्ते कानि सन्ति कौस्तः। द्विर्वचने सुध्युपास्यः। वरे यायावरः। यश्च यङः इति वरच् अतो लोपः। स च आतोलोप इति च इति आलोपे कर्तव्ये न स्थानिवत्। यलोपे यातिः। यातेः यङन्तात् क्ति च अतोलोपः यलोपः। अल्लोपस्य स्थानिवत्वाद् आतोलोपः यलोपः। न च पुनरालोपशङ्क्यः चिनोलुङ्न्यायेन अतोलोपस्य असिद्धत्वात् स्थानिवद्भावाच्च। स्वरे चिकीर्षकः। स नो अतोलोपः। लिति इति ककार इकारस्य उदात्तत्वे कर्तव्ये न स्थानिवत्। सवर्णानुस्वारयोः शिण्ढी। दीर्घे प्रतिदीव्ना। जशि सग्धिश्च मे। अदनं ग्धिः। अदेः क्तिनि बहुलञ्छन्दसि इति घस्लादेशः घसिभसोर्हलि इत्युपधालोपः। झलोझलि इति सलोपः। घत्वं घस्य जष्ट्वं। सहस्य सः इति सूत्रात् स इत्यनुवर्तमाने समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इति सूत्रेण सह। चरि जक्षतुः। अग्रिमं सूत्रमासीत् संयोगान्तस्य लोपः। संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इत्युच्यते। तत्र अलोन्त्यपरिभाषया संयोगान्तस्य इत्येव अस्ति। तदन्तस्य लोपः इति कथम् इति चेत् अलोन्त्यस्य इत्यनेन अन्त्यस्य अलः भवति लोपः इत्युच्यते। तत्र अन्त्यग्रहणप्रयोजनं किम् इत्यपि विचार्यते। संयोगस्य लोपः इत्येव उक्ते येन विधिस्तदन्तस्य इत्यनेन संयोगान्तस्य इत्यर्थः सिद्ध्यति। पुनः अन्तग्रहणं किमर्थम् इति प्रश्नः। तत्र उच्यते द्विर्वचनेन विग्रहलाभार्थं संयोगौ अन्तौ यस्य सः। तत्र संयोगसंज्ञायां पक्षद्वयं विद्यते। हलः अनन्तरा संयोगः इत्युच्यते। अनन्तरयोः हलोः मिलितयोः संयोगसंज्ञा इति एकः पक्षः। प्रत्येकं संयोगसंज्ञा इत्यपरः पक्षः। प्रत्येकं संयोगसंज्ञा इति पक्षे यत्र एकः वर्णः एकस्मिन् पदे अपरः वर्णः अपरस्मिन् पदे अस्ति तत्रापि प्रत्येकं संयोगसंज्ञा इत्यनेन पूर्वपदस्य अन्त्यस्य संयोगसंज्ञायां सत्यां संयोगान्तस्य लोपः इत्यनेन लोपः स्यात्
तन्निवारणार्थं संयोगौ अन्तौ यस्य सः क्रियते। अर्थात् उभौ अपि संयोगसंज्ञकौ वर्णौ यत्र एकस्मिन्नेव पदे तस्य अन्ते स्तः तत्रैव लोपः इति साधयितुं वृत्तौ उत्सर्गेण एकवचनान्तः एव विग्रहः क्रियते इति नियमः। एवं विशेषप्रयत्नेन द्विर्वचनादिकं लभ्यते तदर्थम् अन्तग्रहणम् इति समाधानम्। संयोगान्तस्य लोपः तदन्तस्येति अलोन्त्यपरिभाषया इति भावः। यद्यपि विशेषणेन तदन्तविधिलाभात् संयोगस्य इत्येव सूत्रयितुम् उचितम् तथापि प्रत्येकं संयोगसंज्ञा इति पक्षे दृशत्करोति इत्यादौ लोपं वारयितुं संयोगौ अन्तौ यस्य इति द्विवचनान्तेन समासलाभार्थम् अन्तग्रहणम्। वृत्तौ हि उपसर्जनानाम् एकत्वसङ्ख्या उत्सर्गिकी द्वित्वादिकं तु प्रयत्नलभ्यम् इति भाष्ये स्थितम्। So on this we have the Vartika. This is not the Vartika. Yanah pratishedo vaktavyaha ityeva Vartikam atra ishyate. So this is a अग्रिमं यणः प्रतिषेधो वक्तव्यः इति वार्तिकं तद्विषये विचारः. So this is what we were doing in the last class. I mean we completed it in the last class. यणः प्रतिषेधो वक्तव्यः संयोगान्तस्य लोपे यणः प्रतिषेधो वक्तव्यः इति वार्तिकं. सुध्युपास्यः इत्यनेन सुधी उपास्यः इति स्थिते ईकारस्य यणादेशः क्रियते. सुधुय् उपास्यः तत्र धकार यकारयोः संयोगः अस्ति. संयोगान्तस्य लोपः इत्यनेन लोपो भवतु इत्याक्षेपे यणः प्रतिषेधः. संयोगान्तलोपे यणः प्रतिषेधो भवति इति वाचनिकः प्रतिषेधः. साक्षात् वार्तिककारेण वचनरूपेण प्रतिषेधः पठ्यते इति प्रथमः पक्षः. तत्रैव नवा झलो लोपात् इति वार्तिकं. वार्तिकत्रयमस्ति तत्र. आदौ वार्तिककारः स्वयं वदति प्रतिषेधः वाचनिकतया वक्तव्यः इति. ततः नवा न वक्तव्यम् किमर्थं झलो लोपात्. झलो झलि इति अग्रिमसूत्रात् झल् ग्रहणम् अपकृष्यते. अतः संयोगान्तस्य झलः लोपः भवति इति उच्यते. यण् तु झल् इत्यत्र नान्तर्भवति अतः लोपो न भवति इति द्वितीयं समाधानं. बहिरङ्गलक्षणाद्वा अथवा अन्तरङ्गे लोपे कर्तव्ये बहिरङ्गस्य यणः असिद्धत्वम्. संयोगान्तस्य लोपः इति लोपः अन्तरङ्गः. यतः तन्निमित्तम् अर्थात् पदसंज्ञा तस्मिन्नेव पदे अस्ति. यण् तु बहिर्भूतम् अचम् आश्रित्य प्रवर्तते. अतः अन्तरङ्गे लोपे कर्तव्ये बहिरङ्गस्य यणः असिद्धत्वम्. असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषाम् आश्रित्य लोपः वारयितुं शक्यः इति त्रयः अपि पक्षाः वार्तिककारेणैव उक्ताः. यथोद्देशपक्षे आद्यं वार्तिकद्वयं तृतीयं तु कार्यकालपक्षे. यथोद्देशं संज्ञापरिभाषम् इत्युच्यते. अर्थात् यत्र पठ्यते तत्रैव तेषाम् अर्थः भवति इति. तदा तु त्रिपाद्यां संज्ञानां परिभाषाणां च प्रवृत्तिः न भवति त्रिपाद्याः असिद्धत्वात्. कार्यकालपक्षे तु यत्र विधिः तत्रैव तत्सम्बद्धाः सर्वापि संज्ञाः परिभाषाश्च उपतिष्ठन्ते. तत्र त्रिपाद्यामपि संज्ञानां परिभाषाणां प्रवृत्तिः भवति. अतः अत्र यथोद्देशपक्षे आश्रिते आद्यं वार्तिकद्वयं वाचनिकेन प्रतिषेधेन झलः अपकर्षाद्वा यणः लोपः वारयितुं शक्यः.
कार्यकालपक्षे तु असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषाम् आश्रित्य एणः लोपः वार्यते। कथञ्चिदपि पक्षत्रयेऽपि एणो लोपः न भवति इत्येव सिद्धान्तः। तत्र काव् कलतृ शाल् इत्यत्र काव्य इति कलतृ शाल्व् इत्यस्ति। संयोगान्तलोपेन लोपः भवति इति प्रक्रियाकौमुद्याः व्याख्याने प्रदर्श्यते शेषकृष्णेन। तस्य निराकरणं क्रियते। काव्य कलतृ शाल्व् इति स्थिते लोपः तत्र प्रदर्शितः। तत्र पक्षत्रयेऽपि न सम्भवति। काव्य इत्यत्र यकारस्य, कलतृ इत्यत्र लेफस्य, शाल्व इत्यत्र वकारस्य पक्षत्रयेऽपि लोपः प्रतिषिध्यते। अतः एतानि रूपाणि असाधूनि। यद्यपि संयोगान्तलोपः अङ्गीक्रियते तथापि काव्य इत्यत्र ऊठ् प्राप्नोति, अतः संयोगान्तलोपः न भवत्येव। शाल्व इत्यत्रापि वकारान्तयोः कथञ्चिदपि एतद् रूपं न भवति, संयोगान्तलोपोऽपि न भवति इति सिद्धान्तः। अन्ते अस्ति अयं वाचनिकः प्रतिषेधः, इदं द्वयं प्रत्याख्यानं। तत्र प्रारम्भप्रत्याख्यानयोः किञ्चिदिव फलभेदः दृश्यते। So between the first and the last two, we do find a slight difference. Kutra anunaasikanteshu yatra padam anunaasikantam bhavati tatra pratishedhapakshe lopaha bhavati. Yanah pratishedho vaktavyaha ityukte yanah eva pratishedhaha मकारः वा नकारो वा यदि पदान्ते अस्ति तर्हि तत्र प्रतिषेधः नास्ति, अतः लोपः भवति। गिरिवेश्म इति उदाहरणं दत्तम्। गिरिवेश्म आचष्टे इत्यर्थे तत्र क्यचि पुनः क्विपि गिरिवेश्म इत्यस्ति, तत्र मकारस्य लोपः भवति। प्रत्याख्यानपक्षे तु झलोलोपः इत्युक्ते मकारः न झल्, अतः लोपो न भवति। बहिरङ्गत्वे अपि लोपः न भवति इति गिरिवेट् प्रतिषेधपक्षे लोपे कृते गिरिवेट् इति रूपं भवति। प्रत्याख्यानपक्षे तदभावे गिरिवेश्म इति रूपम् इति किञ्चित् फलभेदः दृश्यते, किन्तु एतादृशानि रूपाणि बहु विरलानि। अतः प्रायेण सर्वत्र पक्षत्रयेणापि संयोगान्तलोपः, यणः संयोगान्तलोपः निषिध्यते इति स्थितिः। यणः प्रतिषेधो वक्तव्यः। यण इति वाचनिकम्। यद्वा वाच्यो व्याख्येयः, व्याख्या च द्वेधा। झलोझली इत्यतः झल् ग्रहणम् अपकृष्य झल एव लोपो विधीयते इति अन्तरङ्गे लोपे कर्तव्ये बहिरङ्गस्य यणः असिद्धत्वम् इति वा। न च षाष्ठी असिद्धपरिभाषा त्रिपादीस्थत्वेन असिद्धम् अन्तरङ्गं लोपं न पश्यति इति वाच्यम् कार्यकालपक्ष अभ्युपगमात्। न च नाजानन्तर्ये बहिष्प्रक्लृप्तिः इति निषेधः तस्य अनित्यत्वात् उत्तरकालप्रवृत्ते लोपे अजानन्तर्याभावाच्च। तथा च वार्तिकम् संयोगान्तस्य लोपे यणः प्रतिषेधः न वा झलो लोपात् बहिरङ्गलक्षणाद्वा इति। इह यथोद्देशपक्षे आद्यं वार्तिकद्वयम्, तृतीयं तु कार्यकालपक्षे इति विवेकः। यत्वाहुः वार्तिककृतो वचनं प्रत्याख्यानप्रकारद्वयं तु भाष्यकृतः इति तन्निर्मूलम् मतभेदे प्रमाणाभावात्। यदप्याहुः काव्यं कलत्रं शाल्वञ्चाचक्षाणः काव् कलत् शाल् अदभ्रयते रथब् इति तदपि न पक्षत्रयेऽपि संयोगान्तलोपस्य दुर्लभत्वात्। आद्यपक्षस्य एकरूप्यार्थं पूर्वं पूर्वम् अन्तरङ्गं परं परं बहिरङ्गम् इति अल्लोपनिलोपयोः असिद्धत्वस्य सुवचत्वात्। अत एव कातन्त्रपरिशिष्टे शुक्लयतेः क्विपि शुक्ल इति उदाहृतम्। वान्तयोः क्विपि ऊठो दुर्वारत्वात् न च स्थानिवत्वम् क्वौ विधिं प्रति तन्निषेधात्। विचि लोपोव्योः इति लोपस्य प्रसङ्गाच्च। गिरिवेश्मयतेस्तु क्विपि यणः प्रतिषेधार्थं वचनारम्भपक्षे गिरिवेट् इति उचितम्, प्रत्याख्यानपक्षे तु मान्तमेव इति दिक्। अग्रिमं वार्तिकमस्ति यणोमयो द्वे वाच्ये। यणः परस्य मयः द्वे वास्तः, मयः परस्य यणः द्वे वास्तः इति पक्षद्वयमपि अस्ति। तत्र शुद्धिभास्यः इत्यत्र मयः परस्य यणः, यण इति षष्ठी मय इति पञ्चमी इति
स्वीकृत्य यकारस्यापि द्वित्वं क्रियते। धकारस्य द्वित्वं यकारस्यापि द्वित्वम् उभयं वैकल्पिकम्। उभयद्वित्वे कृते द्विधं द्वियम् इति एकं रूपम्, धकारस्यैव द्वित्वे द्विधम् एकयम् इति एकं रूपम्, यकारस्यैव द्वित्वे एकधं द्वियम् इत्येकं रूपम्, उभयोः द्वित्वाभावे एकधम् एकयम् इत्येकं रूपम् आहत्य चत्वारि रूपाणि इति सिद्धान्तकौमुद्यां प्रतिपाद्यते। तत्र प्रक्रियाकौमुद्यां व्याख्याने किं क्रियते, सुधुयु उपास्यः एकवारं द्वित्वं कृतं, पुनः धकारस्य द्वित्वं विकल्पेन भवति, पुनरपि यकारस्य द्वित्वं विकल्पेन भवति, तथा सति नवरूपाणि सिद्ध्यन्ति। एतानि चत्वारि पुनर्द्वित्वमपि वैकल्पिकम् इत्यतः एकधं द्विधं त्रिधम् एकयं द्वियं त्रियम् इति सम्भवन्ति। तत्र नवरूपाणि सिद्ध्यन्ति इति प्रतिपाद्यते। तत्र पुनर्द्वित्वम् अशुद्धम् इति दीक्षितानां प्रतिपादनम्। यतः पुनर्द्वित्वं यदि स्वीक्रियते तर्हि रूपानन्त्यं भवति। पुनः द्वित्वं कृतं पुनरपि कर्तुं शक्यते, पुनरपि कर्तुं शक्यते, अतः द्वित्वस्य अन्त्यमेव न भवति। If you keep applying dvitva on the same particle again and again and again, there is no end to it. For infinite times you can keep on applying it and there will be no form anywhere. परिनिष्ठितं रूपं न सम्भवत्येव, रूपानन्त्यं भवति इत्यतः पुनर्द्वित्वम् अशुद्धम् इति अङ्गीकृत्य तस्य प्रमाणान्यपि प्रदर्श्यन्ते दीक्षितैः। यनोमयो द्वे वाच्ये इति पक्षे इति पक्षद्वयस्यापि भाष्ये स्थितत्वात् अर्थात् यणः परस्य मयः द्वित्वम् इति मयः परस्य यणः द्वित्वम् इति च पक्षद्वयमपि भाष्ये स्थितम्। पक्षद्वयस्यापि भाष्ये स्थितत्वात् इति भावः। चत्वारि रूपाणि इति यत्तु वदन्ति धकारयकार उभयद्वित्वे उभयोः पुनर्द्वित्वे लोपविकल्पे अन्यतरद्वित्वे च नवरूपाणि, तथा हि एकधं त्रिधा एकयं द्वियं त्रियं च एवं द्विधं त्रिधं च त्रिधा इति न च अन्तरङ्गे द्वित्वे बहिरङ्गस्य यणः सिद्धत्वं त्रैपादिके अन्तरङ्गे बहिरङ्गपरिभाषा न प्रवर्तते इति विसर्जनीयसूत्रे भाष्यकय्यटयोर्व्यवस्थापितत्वादिति। अत्रेदं वक्तव्यं पुनर्द्वित्वम् अशुद्धम्। एकस्यां व्यक्तौ एकं लक्षणं सकृदेव प्रवर्तते इति एकः पूर्वपरयोः इति भाष्ये सिद्धान्तितत्वात्। अन्यथा द्वित्वानाम् आनन्त्यापत्तेः न च झरोझरी इति हलोयमाम्यमि इति च लोपेन निर्वाहः लोपस्य वैकल्पिकत्वात्। कथमन्यथा त्रिधं त्रियं चेति भवदुक्तिः सङ्गच्छेत। If we argue that anyway, I mean, we can do dvitva but keep deleting those additional forms by lopa. Lopa is always optional. That is how we get a form with three dhakaras. If lopa were compulsory, we would not have a form with three dhakaras. It would stop at two dhakaras, right? Atayeva लोपस्य वैकल्पिकत्वात् कथमन्यथा त्रिधं त्रियं चेति भवदुक्तिः सङ्गच्छेत। किञ्च एवं सति सर्वस्य द्वे इति पुनः पुनः प्रवर्तेत। अतएव लिटिधातोः इति सूत्रे अभ्यासग्रहणं भाष्ये प्रत्याख्यातम्। सन्नन्ताद्यनन्ताद्वा णिचि चङि द्वित्वाभावार्थं तदिति तु कैयटादिभिरुक्तम्। तस्मादिह त्यजवा पञ्चमादीनि रूपाणि स्वीकुरु वा रूपानन्त्यम् इति नवत्वोक्तिः असङ्गतैव। सकारद्वित्वेन अष्टौ विसर्गद्वित्वेन षोडश इति तु अन्यदेतत्। We have additional forms in सुत्युपास्यः। उपास्यः इत्यत्र सकारस्य द्वित्वं सम्भवति, विसर्गस्यापि द्वित्वं सम्भवति, किन्तु तद् भिन्नं सन्धिना जायमानं न। So that does not require a sandhi. Even without a sandhi, उपास्यः इत्यत्र रूपाणि भवन्त्येव। अतः सन्धौ कृते एवं चत्वारि रूपाणि सम्भवन्ति इति प्रदर्श्यते दीक्षितैः। Any questions so far? This is where we stopped 3 weeks ago. If you have anything, we can resolve it now before we move on.
Okay, so we'll move on. There is still something more in this Vartika. न च अंतरंगे द्वित्वे बहिरंगस्य एणो सिद्धत्वं त्रैपादिके अंतरंगे बहिरंग परिभाषा न प्रवर्तते इति विसर्जनीय सूत्रे भाष्यकय्यटयोर्व्यवस्थापितत्वात् इति प्राचां ग्रन्थः. In the course of argument in Yanomayo Dvevache, that is deriving 9 forms, the Prakriya Kaumudi makes a comment saying अंतरंगे द्वित्वे बहिरंगस्य एणः असिद्धत्वं न. तत्र किमस्ति? धातृ अंशः इति वा सुधी उपास्यः इति वा यणादेशः क्रियते. यणादेशे कृते अनचिच इत्यनेन वा यणोमयोद्वेवाच इत्यनेन वा द्वित्वं प्रवर्त्यते. इदानीं द्वित्वम् अन्तरङ्गम्. So it only depends on that word. The nimitta is in the same word, whereas the nimitta for yan is bahirbhuta. अतः yan bahirangah द्वित्वम् अन्तरङ्गम्. अंतरंगे द्वित्वे कर्तव्ये बहिरंगस्य एणः असिद्धत्वं भवतु इति आक्षेपः. असिद्धं बहिरंगम् अंतरंगे इत्यनेन द्वित्वं प्रति एणः असिद्धत्वे सति द्वित्वमेव न स्यात्. इफ वी टेक एण् as असिद्ध, देयर कैन नॉट बी द्वित्व, बिकॉज़ सुधी इति ईकारे स्थिते अनचिच इति द्वित्वं न भवत्येव. न च अंतरंगे द्वित्वे बहिरंगस्य एणः असिद्धत्वं त्रैपादिके अंतरंगे बहिरंग परिभाषा न प्रवर्तते इति विसर्जनीय सूत्रे भाष्यकय्यटयोर् व्यवस्थापितत्वात्. So the reason he gives, that is Prakriya Kaumudi or the Shesha Krishna gives on why there is no asiddhatva is त्रैपादिके अंतरंगे बहिरंग परिभाषा न प्रवर्तते. If there is an antaranga sutra in the tripadi, then we cannot apply bahiranga paribhasha. Iti bhashye siddhantitam iti uchyate. किन्तु एतद् न साधु. त्रैपादिके अंतरंगे बहिरंग परिभाषा न प्रवर्तते इति वक्तुम् अशक्यम्. किमर्थम्? यदप्युक्तं त्रैपादिके अंतरंगे इत्यादि तदपि न. नार्कुटः नार्पत्यः इत्यत्र विसर्गवारणाया वृद्धेः असिद्धत्वस्य तत्रैव भाष्ये स्पष्टत्वात्. Says you are not interpreting the bhashya correctly. Why? नार्कुटः नार्पत्यः इत्यस्ति नृकटेः अपत्यं पुमान् नृपतेः अपत्यं पुमान् इति नृकुटि शब्दाद् अणि तस्यापत्यम् इत्यनेन नृकुटि इत्यस्मात् अण् क्रियते. नृपति शब्दात् ण्य दित्यदित्यादित्यपत्यत्रपदान्यः इत्यनेन ण्य. नृकुटि अ नृपति य इत्यस्ति. तद्धितेष्वचामादेः इत्यनेन आदिवृद्धिः. ऋकारस्य वृद्धौ नार् इति भवति. नार्कुटि नार्पति इत्यस्ति. उरण्डपरः इत्यनेन नपरत्वे. नार्कुटि नार्पति. नार्कुटि अ यस्येति च इत्यनेन इकारस्य लोपे नार्कुटः इति भवति. नार्पति य इकारस्य पुनः यस्येति च इत्यनेन लोपे नार्पत्य इति रूपम्. So that is how we derive नार्कुटः and नार्पत्यः. Now अत्र रेफः अस्ति. खरवसानयोर् विसर्जनीयः इत्यनेन विसर्गः भवतु इति संशयः. नार् कुट इत्यस्ति. खरि परे ककारस्य खर्वर्णत्वात् अत्रापि पकारस्य खर्वर्णत्वात् रेफस्य स्थाने विसर्गः भवतु इति आक्षेपः. खरवसानयोर् विसर्जनीयः इत्यनेन तत्र किं क्रियते? विसर्गवारणाय वृद्धेः असिद्धत्व प्रतिपाद्यते. He says अंतरंगे विसर्गे कर्तव्ये वृद्धिः असिद्धा. वृद्धेः निमित्तमस्ति प्रत्ययः. नार्कुट अ इति यः अण् प्रत्ययः ण्य प्रत्ययो वा सः वृद्धेः निमित्तम्. बहिर्भूत निमित्तकत्वात् विसर्गस्य निमित्तत्तु अयं ककारः पकारो वा अन्तरङ्गम्. बहिर्भूत निमित्तत्वात् वृद्धिः असिद्धा. अन्तरङ्गे विसर्जनीये कर्तव्ये बहिरङ्गा वृद्धिः असिद्धा. असिद्धत्वात् न भवति इति भाष्ये एव प्रतिपाद्यते. So to operate asiddham bahirangam antarange here, खरवसानयोर् विसर्जनीयः is in the tripadi, whereas वृद्धि तद्धितेष्वचामादेः is in the सपार सप्ताध्यायी. यदि त्रैपादिके अंतरंगे बहिरंग परिभाषा न प्रवर्तते इति स्वीक्रियेत तर्हि अत्र कथम्? नार्कुटः नार्पत्यः इत्यत्र वृद्धि निवारणं कथम्? तत्र तु बहिरंग परिभाषाम् आश्रित्यैव वृद्धिः विसर्गः वारितः भाष्यकारेणैव. अतः इदं वचनम् असाधु. The statement is wrong. In principle it is wrong. Okay.
बहिर्भूत प्रत्यय निमित्ता वृद्धिः बहिरंगा अंतरंगे विसर्गादेशे कर्तव्ये असिद्धा इति बहिरंग परिभाषाश्रेणात् वारिता भाष्यकारेण संयोगान्तलोपे यणः प्रतिषेधः इत्यस्य बहिरंगत्वेन प्रत्याख्यातत्वात्. So even in संयोगान्तलोपे यणः प्रतिषेधो वक्तव्यः इति यदुच्यते तत्रापि वार्तिककारेणापि किमुच्यते बहिरंगलक्षणाद्वा. अर्थात् किम् असिद्धं बहिरंगे अन्तरंगे इति परिभाषाम् आश्रित्य यणः लोपः वारयितुं शक्यः इति वाचनिकं प्रतिषेधं वाचनिकस्य प्रतिषेधस्य प्रत्याख्यानं करोति वार्तिककारः. भाष्यकारोऽपि तदङ्गीकरोति. अतः त्रैपादिके अन्तरंगे बहिरंग परिभाषा न प्रवर्तते इति वक्तुं न शक्यते. सो दैट स्टेटमेंट इज रॉन्ग. स्वयमपि तथैव अनूदितत्वात्. अस्मिन् विषये संयोगान्तलोपेन प्रतिषेधः इत्यत्र स्वयमपि अर्थात् प्रक्रियाकौमुदीकारेणापि तथैव अर्थात् बहिरंगत्वेन प्रत्याख्यानम् इति अनूदितमस्ति. तथा सति किं भवति तत् न साधु. त्रैपादिके अन्तरंगे बहिरंग परिभाषा न प्रवर्तते इति वक्तुम् अशक्यम्. तर्हि कथं द्वित्वम्? सुधी उपास्यः इत्यत्र शुद्ध्यपास्यः इत्यस्ति. यदि असिद्धं बहिरंगम् अन्तरंगे इत्युच्यते तर्हि अत्र द्वित्वं न स्यात्. कथं तत्र द्वित्वस्य सिद्धिः इति चेत् तस्मादिह यथोद्देशपक्षः ग्राह्यः बहिरंग परिभाषायाः अप्रवृत्तये. Therefore, we cannot say that the Bahiranga Paribhasha does not operate at all in the Tripadi. We have to take two views. There is Yathodesha Paksha, there is Karyakala Paksha. Yathodesha Pakshe Tripadyam Parvrittihi na bhavati, Karyakala Pakshe tu bhavati iti angikaraniyam bhavati. अतः अत्र द्वित्वे कर्तव्ये यथोद्देश पक्षः आश्रियते. यथोद्देश पक्षम् आश्रित्य बहिरंग परिभाषा न प्रवर्तते अतः द्वित्वं भवति इति वक्तव्यम्. You cannot just put a blanket ban on Bahiranga Paribhasha operating in a Tripadi. There are two options. In the Karyakala Paksha, it will operate. Using that, we can prevent Visarga in Narkutaha Narpatyaha. We can prevent Sanyogantasya Lopaha for Yen. Okay? There are also cases where it will not operate. So those cases will be treated under Yathodesha Paksha, as in case of Dvitva. So even after Yen, we can apply Dvitva by resorting to Yathodesha Paksha. Okay. There is a question. Pratyakhyanam. Pratyakhyanam is to reject something. So he says, the Vartikakara says, Yanah Pratishedaha Vaktavyaha. We have to specifically give a statement that Yen Sanyogantasya Yanah Lopaha na bhavati. So then that statement is rejected. It is not required to specifically state it. By using Bahiranga Paribhasha, we can get the desired result. So it is Pratyakhyana. So there is Sutra Pratyakhyana, where the Bhashakara says this sutra is not necessary because the result can be achieved through some other means. Any other questions? तस्मादिह यथोद्देशपक्षः ग्राह्यः बहिरङ्गपरिभाषायाः अप्रवृत्तये. तथा च भाष्ये मयः परस्य यणः द्वित्वे दध्यत्र इति उदाहृतम्. भाष्यकारेणापि अत एव दधि अत्र यणादेशे कृते दध्यत्र. अत्र मयः परस्य यणः नाम यकारस्य द्वित्वं भवति इति उदाहरणं दत्तम्. न च एवमपि इकोसवर्णे इति शाकलेन रूपान्तरमस्तु इति वाच्यम्. अत्र उच्यते सुधी उपास्यः इत्यत्र यण् भवति द्वित्वं भवति भवतु. पदान्त इकः असवर्णे अचिपरे प्रकृत्या स्युः ह्रस्वश्च वा इति सूत्रार्थः. इकोसवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रम् प्रगृह्य प्रकरणे अधीतम्. We studied in this in the प्रकृतिभाव प्रकरण after the सन्धि. पदान्त इकः यत्र पदान्ते इक्वर्णः अस्ति असवर्णे अचिपरे प्रकृत्या स्युः तत्र प्रकृतिभावः भवति. ह्रस्वश्च तस्य इकः ह्रस्वोऽपि भवति विकल्पेन इत्युच्यते. अतः तत्र उदाहरणं किमस्ति चक्री अत्र. चक्री इति पदान्तं तत्र इकः ह्रस्वे चक्रि अत्र
ह्रस्वे प्रकृतिभावे चक्रि अत्र इति रूपं यणि चक्रि अत्र एवम् अत्रापि सुधी उपास्यः इत्यत्र सुध्युपास्यः इति चत्वारि रूपाणि प्रदर्शितानि सुधि उपास्यः इति एकं रूपं भवतु इत्याक्षेपः न च एवमपि इकोसवर्णे इति शाकलेन रूपान्तरमस्तु सुधि उपास्यः इति एकं रूपं भवतु इति न वाच्यम् so that argument will not hold वै समासे तन्निषेधात् न समासे इति वार्तिकमस्ति समासे इदं न प्रवर्तते चक्री अत्र इत्यत्र तु समासः नास्ति भिन्नं पदं चक्रिन् इत्यस्य प्रथमैकवचने चक्री चक्री अत्र इति भिन्नं पदं तत्र भवति समासे न भवति न च नित्यसमासे एव तन्निषेधः इति वाच्यम् वस्तुतः वार्तिककारमते नित्यसमासे इदं सूत्रं न भवति इति उच्यते नित्यसमासः नाम यत्र विग्रहः प्रदर्शयितुं न शक्यते तादृशः समासः तत्रैव निषेधः इति वार्तिककारस्य मतं किन्तु भाष्ये नित्यग्रहणस्य प्रत्याख्यातत्वात् so the vartikakara says nityasamaase na the bhashyakara rejects that nityasamase eva na bhavati iti na samase na bhavati ityeva vartikam samase इयम् अयम् विधिः इकोसवर्णे इति विधिः न भवति अतः सुध्युपास्यः इत्यत्र सुधि उपास्यः इति रूपं न सम्भवति यथोत्तरं मुनीनां प्रामाण्यात् वार्तिककारः नित्यसमासे इति वदति भाष्यकारः समासे इति वदति किं ग्रहणीयं which should we accept the vartikakara's mata or the bhashyakara's so the standard rule in our shastra is yathottaram muninam pramanyam उत्तरोत्तरम् अतिक्रम्य पाणिनेन यदुक्तं तदपेक्षया just a second please यथोत्तरं मुनीनां प्रामाण्यं पाणिनिः कात्यायनः अथवा वररुचिः पतञ्जलिः इति क्रमः तत्र मुनीनां त्रिमुनिव्याकरणं त्रयः मुनयः तत्र मुनीनां परस्परप्रामाण्यं यथोत्तरं पाणिन्यपेक्षया वररुचेः प्रामाण्यं तदपेक्षया उभयोरपेक्षया भाष्यकारस्य प्रामाण्यं So if there is a conflict between what Panini states and Katyayana states, we always accept the view of Katyayana. That is why we have the Vartikas. Vartikas are essentially amendations to the sutra. We always accept what the Vartikakara says. So if there is a conflict between what Panini says and what Patanjali says, or a conflict between what Katyayana says and what Patanjali says, Patanjalehe matasya pramanyam. What Patanjali says is the most acceptable. So atrapi nitya samase iti vartikakaraha samase iti bhashyakaraha samase nishedhasyaiva grahyatvam bhashyakaroktvatvat. Because that is what has been told by the bhashyakara, we say that samase shakala vidhihi na bhavati. Okay, any questions? There is one more question here. Suddhyupasyah ityatra astu yanadeshe krute chatvari rupani siddhyanti dvitvena yan bhavati va ityeva prashnah. Can we operate yan here? Nanu iha yaneva durlabhaha. We cannot have yan. Why? Sudhi shabdasya dhyayatehe samprasaranena nishpannatvena samprasaranacha iti purvarupapattehe iti chet. Is a question. What is the answer for this? So what if we say we cannot have yan here at all? Why? How do we derive this sudhi? Dhyai chintayam iti dhatuhu. Shobhanam dhyayati ityarthe su dhyai ityasya samasaha. Dhyai ityasmat kvip bhavati. Dhyayate samprasaranam cha iti. I think this is an Unadi Sutra. I am not very sure. But I could not find this. But I think this is an Unadi Sutra. So the dhyai will get kvip and also get samprasaranam. So samprasaranam nama yakarasya samprasaranam ikaraha agre aikaraha asti v iti kvip. Tenaiva samprasaranam tenaiva kvip.
ध इ ऐ इति स्थिते सम्प्रसारणाच्च सम्प्रसारणाद् अचिपरे पूर्वरूपं भवति. Whenever we do samprasarana, immediately when followed by ach, it will get purvarupa. Okay. So the ikara and aikara, there is only ikara which remains. It becomes sudhi v halaha ityanena dirghaha. Okay. Sudhi v iti bhavati. So repavantasya upadhayaha dirghaha syat. Sudhi v iti. Tataha vera praktasya ityanena vakarasya lopaha sudhi iti siddhyati. This is how we derive sudhi. Now, this ikara is derived from samprasarana. Samprasarana jatasya ikarasya achipare. Now again when we have upasyaha, achipare punaha samprasaranacha iti purva rupa prasangat. So again can we apply samprasarana? So samprasaranacha. Initially we did once, but that was for this ikara and this aikara. Now it is not the same lakshya. Lakshyam bhinnam asti. I am ikaraha asmat achipare punaha सम्प्रसारणाच्च इत्यनेन पूर्वरूपं कर्तुं शक्यते वा. यदि पूर्वरूपं भवति तर्हि यणादेश एव न भवति. We do not have yan at all. So there is no question of having four forms. Is an akshepa. ननु इह यणेव दुर्लभः सुधी शब्दस्य ध्यायतेः सम्प्रसारणेन निष्पन्नत्वेन सम्प्रसारणाच्च इति पूर्वरूपापत्तेः इति चेत् न सम्प्रसारणपूर्वत्वे समानाङ्गग्रहणम् इति वार्तिकोक्तेः. किं वदति वार्तिककारः? यत्र सम्प्रसारणे पूर्वरूपं कर्तव्यं तत्र समाने अङ्गे सम्प्रसारणस्य अचश्च स्थितिः समानाङ्गग्रहणम्. सम्प्रसारणं यदस्ति तस्मात् परः यः च उभयोः समानाङ्गत्वे, when both of them are present in the same anga. Okay, like you see here sudhi is one anga. Same, you have ikara, aikara together in the same anga. It is both of them are part of this jai. So tatraiva purvarupam bhavati. Atra tu sudhi iti bhinnam angam, upasyaha iti bhinnam. Samprasarana is in a different anga and the ach following is in a different anga. Samananga grahanam iti vartikoktehe na bhavati. Iti ekam samadhanam. Samprasarana sthanikasya atathatvatvacha. And also this ikara is not directly samprasarana. Right? Atra ikaraha eva samprasaranam. तत्स्थाने कृतस्य दीर्घादेशस्य हलः इत्यनेन दीर्घः आदेशः क्रियते तस्य स्थानिवद्भावः नास्ति. We cannot say it is a samprasarana by स्थानिवद्भावः because it is alvidhi. यत्र alvidhiः अस्ति तत्र स्थानिवद्भावः भवितुं नार्हति. alvidhitवात् स्थानिवद्भावः नास्ति. ईकारः यः अस्ति सम्प्रसारणस्थानिकः, सम्प्रसारणस्य स्थाने यः इकारः तस्य अतथात्वात् नाम तस्य असम्प्रसारणत्वात् सः सम्प्रसारणं न. अतः अत्र सः आक्षेपः न सम्भवति. You cannot say that there can be पूर्वरूपा because first thing समानाङ्गग्रहणम् अपेक्ष्यते. द्वितीयं तु एतत् सम्प्रसारणमेव न. It is not a samprasarana at all because it is an adesha of a samprasarana and by sthanivadbhava we prevent, because there is no sthanivadbhava, we cannot treat it as a samprasarana at all. So there is no question of doing a purvarupa. एवं दीर्घस्य इकारस्य सम्प्रसारणत्वाभावे पूर्वरूपप्रसक्तिस्तु नास्त्येव. So there is no question of there being a purvarupa. Okay. So that is one question. There is one more. Nacha evamapi nabhusudhiyoho iti yan nishedhah shankyah. There is one rule 6485 which says for bhu and sudhi, for these two words there is no yan. इत्युच्यते. तर्हि अत्र सुधी शब्दः अस्ति अतः यण् निषेधः भवेत्. न च एवमपि एतयोः यण् न स्यादचि इत्युच्यते. सो नभूसुधियोः इति यण् निषेधः शङ्क्यः. आङ्गत्वेन प्रत्यये परतः एव तस्य प्रवृत्तेः. This is 6-4. From 6-4-1 we have the अंगाधिकार. अतः अंगत्वेन प्रत्यये परे, अंगम नाम प्रत्यये परे कार्यं भवति. So when followed by a pratyaya, there is no yan. Now here upasyaha is not a pratyaya. Ataha atra yan nishedhaha na bhavati. Iti ekam samadhanam. Angatvena pratyaye parataha eva tasya pravrittehe. Anantarasyeti nyayena eranekachaha iti
ओस्सुपि इति च सूत्रद्वयेन प्राप्तस्य इव निषेधाच्च and also anantarasya vidhirva bhavati pratishedho va bhavati iti paribhasha. So either a vidhi or a pratishedha will apply only to that which is immediately preceding or following. Yeah? So now this nabhusudhiyoho is given in the context of eranekacho sanyoga purvasya and ossupi. Eranekachaha is the second yan sutra. The yan ikoenachi is the principal one. There is also one eranekacho sanyoga purvasya and ossupi for e and u. We have studied the sutras in the Shabdadhikara. Okay. So, evam uktva 82-83 uktva nabhusudhiyoho ityuchyate. Ataha abhyam sutrabhyam yatra yan prapnoti bhu shabdasya ossupi iti sudhi shabdasya eranekacho iti tatraiva tasyaiva nishedhaha tatu sakshad nishedhaha iti samadhanadvayam. One is that this nishedha will apply only when followed by a pratyaya, because it is in the Angadhikara. Second, anyway it is not a nishedha for a general end. It is a nishedha for the end obtained through eranekajaha and ossupi. Ataha idamopi na bhavati. Yaneva na bhavati iti akshepadvayam nirakritam. Any questions? So this is one thing to remember, that why Dikshitar chose Sudyupasyaha for as an example, as the first example for this Yan Sandhi is a question that has been raised. He lists so many reasons. There are 6 or 7 reasons of why he chose Sudyupasyaha and not just any example. I mean, even one example. It can be any example. You have thousands of examples of Yan. But why he chose this particular example is to give rise to these questions and answer them. So he has everything in mind while he is bringing about this one example, Sudhi. So these questions, Nabhu Sudhi Oho, or the question, the previous one, like because it is Samprasarana, they will not arise if you take some other example. If you take Gauri Api, or whatever, you cannot have these questions. Okay, so there are so many questions he is attempting to answer using a single example. That is one of the geniuses of Dikshitar. How he composes his vritti, sutrartha, and how he selects his examples. Both are exemplary. That is one of the reasons why the Siddhanta Kaumudi is so much appreciated. Okay. So we'll stop here and continue in the next class. ध्यायन् ध्यायम् परम् ब्रह्मस्मारम् स्मारम् गुरोर्गिरः सिद्धान्तकौमुदी व्याख्याम् कुर्मः प्रौढमनोरमाम्.